अथ केनोपनिषत् शान्तिमन्त्रः हरिः ॐ आप्यायन्तु ममाङ्गानि वाक् प्राणश्चक्षुश्रोत्रमथोबलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदं माहं ब्रह्म निराकुर्याम् मामा ब्रह्म निराकरोत् अनिराकरणमस्तु अनिराकरणं मेस्तु तदात्मनि निरतेय उपनिषत्सु धर्मास्ते मयि सन्तु ते मयि सन्तु ॐ शान्ति शान्ति शान्तिः अथ प्रथमः खण्डः केनेषितं पतति प्रेषितं मनः केन प्राणः प्रथमः प्रेति युक्तः केनेषितां वाचमिमां वदन्ति चक्षुश्रोत्रं कौ देवो युनक्ति श्रोत्रस्य श्रोत्रं मनसो मनो यद् वाचोह वाचं सौ प्राणस्य प्राणः चक्षुषश्चक्षुरतिमुच्यधीराः प्रेत्यास्माल्लोकादमृता भवन्ति न तत्र चक्षुर्गच्छति न वाग्गच्छति नो मनः न विद्मो न विजानीमो यथेतदनुशिष्या अन्यदेव तद्विदितादथो अविदितादधि इति शुश्रुमपूर्वेषां येनस्तद्व्याचचक्षिरे यद्वाचानभ्युदितं येन वागभ्युद्यते तदेव ब्रह्मत्वं विद्धि नेदं यदिदमुपासते यन्मनसा न मनुते येनाहुर्मनो मतं तदेव ब्रह्मत्वं विद्धि नेदं यदिदमुपासते यच्चक्षुषा न पश्यति येन चक्षूंषि पश्यति तदेव ब्रह्मत्वं विद्धि नेदं यदिदमुपासते यच्छ्रोत्रेण न शृणोति येन श्रोत्रमिदं श्रुतं तदेव ब्रह्मत्वं विद्धि नेदं यदिदमुपासते यत्प्राणेन न प्राणिति येन प्राणः प्रणीयते तदेव ब्रह्मत्वं विद्धि नेदं यदिदमुपासते इति प्रथमः खण्डः अथ द्वितीयः खण्डः यदि मन्यसे सुवेदेतीदभ्रमेवापि नूनं त्वं वेत्थ ब्रह्मणो रूपं यदस्य त्वं यदस्य देवेष्वथनुमीमांस्यमेव ते मन्ये विदितं नाहं मन्ये सुवेदेति नो न वेदेति वेद च यो नस्तद्वेद तद्वेद नो न वेदेति वेद च यस्यामतं तस्य मतं मतं यस्य न वेद सः अविज्ञातं विजानतां विज्ञातमविजानतां प्रतिबोधविदितममृतमृतत्वं हि विन्दते आत्मना विन्दते वीर्यं विद्यया विन्दते मृतम् इह चेदवेदीदथ सत्यमस्ति न चेदिहावेदीन्महती विनष्टिः भूतेषु भूतेषु विचित्यधीराः प्रेत्यास्माल्लोकादमृता भवन्ति इति द्वितीयः खण्डः अथ तृतीयः खण्डः ब्रह्म देवेभ्योऽभिजिज्ञे तस्य ह ब्रह्मणो विजये देवा अमहीयन्त त एक्षन्त अस्माकमेवायं विजयोऽस्माकमेवायं महिमेति
तद्धेषां विजज्ञो तेभ्योह प्रादुर्बभूव तन्नव्यजानत किमिदं यक्षमिति तेऽग्निमब्रुवञ्जातवेदः एतद्विजानीहि किमेतद्यक्षमिति तथेति तदभ्यद्रवत्तमभ्यवदत्कोऽसीति अग्निर्वा अहमस्मीत्यब्रवीज्जातवेदा वा अहमस्मीति तस्मिंस्त्वयि किं वीर्यमिति अपीदं सर्वं दहेयं यदिदं पृथिव्यामिति तस्मै तृणं निदधौ एतद्दहेति तदुपप्रेयाय सर्वजवेन तन्न शशाकदग्धुं सतत एव निववृतेनैतदशकं विज्ञातुं यदेतद्यक्षमिति अथ वायुमब्रुवन् वायो एतद्विजानीहि किमेतद्यक्षमिति तथेति तदभ्यद्रवत्तमभ्यवदत्कोऽसीति वायुर्वा अहमस्मीत्यब्रवीत् मातरिष्वा वा अहमस्मीति तस्मिंस्त्वयि किं वीर्यमिति अपीदं सर्वमाददीयं यदिदं पृथिव्यामिति तस्मै तृणं निदधौ एतदादत्स्वेति तदुपप्रेयाय सर्वजवेन तन्न शशाका दातुं सतत एव निववृतेनैतदशकं विज्ञातुं यदेतद्यक्षमिति अथेन्द्रमब्रुवन्मघवन्नेतद्विजानीहि किमेतद्यक्षमिति तथेति तदभ्यद्रवत्तस्मात्तिरोदधे स तस्मिन्नेवाकाशे स्त्रियमाजगाम बहुशोभमानामुमां हेमवतीं तां होवाच किमेतद्यक्षमिति इति तृतीयः खण्डः अथ चतुर्थः खण्डः सा ब्रह्मेति होवाच ब्रह्मणो वा एतद्विजये महियध्वमिति ततो हैव विदाञ्चकार ब्रह्मेति तस्माद्वा एते देवा अतितरामिवान्यान् देवान् यदग्निर्वायोरिन्द्रः ते ह्येनन्नेदिष्ठं पस्पृशुः ते ह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्माद्वा इन्द्रो अतितरामिवान्यान् देवान् स ह्येनन्नेदिष्ठं पस्पर्श स ह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्येष आदेशो यदेतद्विद्युतो व्यद्युतदा इति इन्यमिमिषदा इत्यधिदैवतम् अथाध्यात्मं यदेतद्गच्छतीव च मनो न चेननुपस्मरत्यभीक्ष्णं सङ्कल्पः तद्ध तद्वनं नाम तद्वनमित्युपासितव्यं स य एतदेवं वेद अभिहैनं सर्वाणि भूतानि संवाञ्छन्ति उपनिषदं भो ब्रूहीति उक्तात उपनिषत ब्राह्मीं वावत उपनिषदमब्रूमेति तस्यैतपोदमः कर्मेति प्रतिष्ठा वेदाः सर्वाङ्गानि सत्यमायतनं यो वा एतामेवं वेद अपहत्य पाप्मानमनन्ते स्वर्गे लोके ज्येये प्रतितिष्ठति प्रतितिष्ठति इति चतुर्थः खण्डः केनोपनिषत्समाप्ता हरिः ॐ।